ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय तमवस्थितम् ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समवस्थितं दैवतैश्च समागम्य द्रष्टमभ्यागतो रणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहौ जपे नित्यं अक्षय्यौ परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुगर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भु स्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुर्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः रविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय
वह्नये विश्वकर्मणे नमस्तमोऽभिविघ्नाय रुचये लोकसाक्षिणे नाशायत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एव सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतुवैश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवः पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागच्छो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रोक्ष जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतं सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अधरविरवदन्निरीक्ष्य रामम् मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः सूर्यनारायणो देवता सूं बीजं यं शक्तिः मम कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः आदित्याय अङ्गुष्ठाभ्यां नमः अरुणाय तर्जनेभ्यां नमः दिवाकराय मध्यमाभ्यां नमः प्रभाकराय अनामिकाभ्यां नमः सहस्रकिरणाय कनिष्ठिकाभ्यां नमः मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः एवं हृदयादिन्यासः भूर्भुवः सुवरोमिति दिग्बन्धः ध्यायेत् सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करम् भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिम् भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम् भक्ताभीष्टवरप्रदं दिनमणिं
మార్తాండం ఆద్యం శుభం. కాలాత్మా సర్వభూతాత్మా వేదాత్మా విశ్వతోముఖః జన్మ మృత్యు జరా వ్యాధి సంసార భయనాశనః బ్రహ్మస్వరూప ఉదయే మధ్యాహ్నే తు మహేశ్వరః హస్తకాలే స్వయం విష్ణుః త్రయీమూర్తిర్దివాకరః హస్తకాలే స్వయం విష్ణుః త్రయీమూర్తిర్దివాకరః చక్రరథో యస్య దివ్యః కనకభూషితః సోయం భవతు నః ప్రీతః పద్మహస్తో దివాకరః పద్మహస్తః పరం జ్యోతిః పరేశాయ నమో నమః అండయో నిర్మహాసాక్షి ఆదిత్యాయ నమో నమః అండయో నిర్మహాసాక్షి ఆదిత్యాయ నమో నమః. కమలాసన దేవేశ ఆదిత్యాయ నమో నమః ధర్మమూర్తిర్దయామూర్తిః సత్వమూర్తిర్నమో నమః సకలేశాయ సూర్యాయ శాంతేశాయ నమో నమః క్షయాపస్మారగుల్మాది దుర్దోషవ్యాధినాశనం క్షయాపస్మారగుల్మాది దుర్దోషవ్యాధినాశనం సర్వజ్వరహరం చైవ కుక్షిరోగ నివారణం ఏతత్ స్తోత్రం శివ ప్రోక్తం సర్వసిద్ధికరం పరం సర్వసంపత్కరం చైవ సర్వాభీష్టప్రదాయకం సర్వసంపత్కరం చైవ సర్వాభీష్టప్రదాయకం. ఇతి శ్రీ సూర్యనారాయణ